श्रीगुरुभ्यो नमः। तदनन्तरम् आख्यातार्थव्यापाराश्रयस्य कर्तृत्वे पाचयति देवदत्तः विष्णुमित्रेण इत्यस्य विष्णुमित्रस्य अकर्तृतापत्तौ तृतीया अनापत्तेः। तत्र गतिबुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणां कः अर्थः? अन्यन् धातोः अवस्थाद्वयम्, अन्यन्तावस्था न्यन्तावस्था इति। अन्यन्तावस्था इत्युक्ते निच् प्रत्यय रहिता अवस्था, न्यन्तावस्था इत्युक्ते निच् प्रत्ययेन सहिता काचन अवस्था। तर्हि निच् कदा प्रयुज्यते? हेतुमति च इति सूत्रेण, हेतुमति च इति सूत्रेण हेतुमान् कश्चन व्यापारः। हेतुमान् इत्युक्ते हेतुमान् हेतुः अस्य अस्ति इति हेतुमान्। हेतुमान् इति कः उच्यते? व्यापारः उच्यते। हेतुः नाम कः? तत्प्रयोजको हेतुश्च इति सूत्रम्। स्वतन्त्रः कर्ता लोके तावत् हेतुः हेतुः इत्युक्ते कारणम् उच्यते। हेतुः सर्वमपि कारणजातं हेतुः इति उच्यते। अस्माकं शास्त्रे हेतुः इति काचन संज्ञा। कस्य इत्युक्ते स्वतन्त्रः कर्ता इति यः स्वतन्त्रः विद्यते तस्य यः प्रयोजकः विद्यते, स्वतन्त्रः कश्चन, तस्य यः प्रयोजकः विद्यते तस्य किं नाम? हेतुः। उदाहरणार्थं प्रकृते पाकव्यापारः। कः व्यापारः? पाकव्यापारः। विष्णुमित्रः पाकं कुरुते। तर्हि पाकव्यापारस्य आश्रयः कः? विष्णुमित्रः। पाकव्यापारं प्रति स्वतन्त्रः कः? विष्णुमित्रः। एवञ्च स्वतन्त्रत्वात् तस्य स्वतन्त्रः कर्ता इति विष्णुमित्रस्य कर्तृसंज्ञा। तत्प्रयोजकः विष्णुमित्रं प्रयोजयति, विष्णुमित्रं प्रेरयति देवदत्तः। तस्य का संज्ञा? हेतुः इति संज्ञा। तत्प्रयोजकः हेतुः। सूत्रं तावत् तत्प्रयोजकः हेतुः इति नास्ति, तत्प्रयोजकः हेतुश्च इति विद्यते। अतः स्वतन्त्रकर्तुः यः प्रयोजकः तस्य हेतुः इत्यपि संज्ञा, कर्ता इत्यपि संज्ञा। तर्हि प्रकृते देवदत्तः अपि कर्ता, विष्णुमित्रः अपि कर्ता। उभयोः भेदप्रदर्शनार्थम् एवं प्रयुज्यते। देवदत्तः प्रयोजककर्ता, विष्णुमित्रः प्रयोज्यकर्ता। देवदत्तः प्रयोजककर्ता, விஷ்ணுமித்ரா பிரயோஜ்யகர்த்தா. சும்மா ஒரு விஷயத்தை சொன்னோம் உனக்கு தெரிஞ்சுக்கணுன்றதுக்காக. பவத்து तत्र प्रयोजककर्ता कः? देवदत्तः. देवदत्तः अस्य अस्ति इति हेतुः किल? देवदत्तः हेतुः अस्य अस्ति इति हेतुमान् इति व्यापारः उच्यते। कुत्र विद्यमानः व्यापारः? देवदत्ते विद्यमानः व्यापारः। हेतुः अस्य अस्ति इति हेतुः कस्य अस्ति? देवदत्तनिष्ठव्यापारस्य। देवदत्तनिष्ठः कश्चन व्यापारः। स च व्यापारः किं रूपः? प्रेरणारूपः। प्रेरणारूपः व्यापारः किमिति उच्यते? हेतु. हेतुः न, हेतुमान् इति उच्यते. புரியுதா? உங்களுக்கு இதெல்லாம் தெரிஞ்சிருக்காது. நீங்கள் ஹேத்துமான்னா ஏதோ நினச்சிட்டு இருப்பா. ஹேத்துமான்னு இன்னும் கேட்டால் ஹிந்தி படிக்கும்போது ஹேத்துமான்னு இவன் தேவதத்தனே ஹேத்துமான்னு சொல்லுவான். அவன் தேவதத்தன் ஹேத்துமான் இல்லை, தேவதத்தன் என்ன? ஹேத்து தான். हेतुमान देवदत्तनिष्ठमान प्रेरणा व्यापारम तर्हि धातुं स्वीकुर्मः। कः धातुः? पच् धातुः।
पच धातुः कः अर्थः विक्लिप्तिः तदनुकूलः व्यापारः अस्माकं ನಮ್ಮ ಪಕ್ಷನ ಮೊದಲು ಯೋಚಿಸணும் अस्मत् पक्षतः कः विक्लिप्तिः तदनुकूलः व्यापारः तदनुकूलव्यापारः कुत्र विद्यते विष्णुमित्रे विद्यते लिया परन्तु तावत्पर्यन्तमेव अर्थः इति न प्रकृते देवदत्तनिष्ठव्यापारपर्यन्तम् अर्थः स्वीकर्तव्यः तर्हि बच धातुः विक्लिप्त्यनुकूल व्यापारानुकूल व्यापारः सः अन्ते व्यापारः उक्तः किल सः व्यापारः कीदृशः विद्यते हेतुमान् विद्यते तर्हि धातोः परत्र निच् प्रत्ययः भवति कस्मिन् अर्थे हेतुमति च हेतुमति